नमस्कार मित्राणि शुभसन्ध्या। कांट्राक्ट टीचर 20-21 संस्कृतपरीक्षायाः पूर्वं वयं पुनः अद्य एकं नूतन अभ्यासपत्रस्य अभ्यासं कुर्मः। अद्यापि वयं संस्कृतशिक्षणसन्दर्भात्, संस्कृतव्याकरणशिक्षणसन्दर्भात्, पुनश्च संस्कृतसाहित्यसन्दर्भात् ये परीक्षा उपयोगिनः प्रश्नाः सन्ति तेषाम् उपरि चर्चां कुर्मः। यदि भवन्तः संस्कृतशिक्षणसन्दर्भात् यदि कुत्रचित् संशयः अस्ति तर्हि भवन्तः कमेण्ट् बाक्स् मध्ये प्रश्नं कुर्वन्तु, तस्य उत्तरम् अहं अवश्यं दास्यामि। यदि भवन्तः व्यक्तिगतरूपेण अपि प्रष्टुम् इच्छन्ति तर्हि व्यक्तिगतदूरवाणीसङ्ख्या अपि डिस्क्रिप्शन् मध्ये अस्ति, ततः अपि भवन्तः दूरवाणीं कर्तुम् अर्हन्ति। भवन्तः पूर्णरूपेण एतस्य अभ्यासं कुर्वन्तु, अन्ते अपि वदन्तु भवन्तः कियत् अङ्कान् आनीतवन्तः। तर्हि आरम्भं कुर्मः। इदानीं प्रथमप्रश्नः अस्ति डेस् नाम शब्दानुशासनम्। शब्दानुशासनम् इत्युक्ते किम् इति सरलः प्रश्नः अस्ति। प्रायः सर्वे उत्तरं जानन्ति एव। व्याकरणं नाम शब्दानुशासनम्। अग्रे पुनः गच्छामः। व्याकरणं कतिविधम्? व्याकरणसन्दर्भात् एव प्रश्नः अस्ति। व्याकरणशिक्षासन्दर्भात् व्याकरणं कतिविधम्? विकल्पाः सन्ति द्वयं, त्रयं, चत्वारि, एकं, चत्वारि इति। चत्वारः विकल्पाः सन्ति, द्वयं, त्रयम्, एकं, चत्वारि इति। ये उत्तरं समीचीनं जानन्ति ते अत्र कामेण्ट् बाक्स् मध्ये अपि उत्तरं लेखितुम् अर्हन्ति। अस्माकं व्याकरणं कतिविधम् इति। बहु सम्यक्। व्याकरणं भवति द्विविधम्। अवगच्छन्तु सर्वे, व्याकरणं द्विविधं भवति। एकमस्ति तात्विकव्याकरणम्, अन्यमेकमस्ति प्रायोगिकव्याकरणं। पुनः एकवारं वदामि, एकमस्ति तात्विकव्याकरणम्, अन्यमेकमस्ति व्यावहारिकव्याकरणम्। एवं प्रकारेण व्याकरणं द्विविधं भवति। व्यावहारिकव्याकरणस्य अपि अन्य एकं नाम अस्ति, तस्मिन् विषये अग्रे अपि चर्चां कुर्मः। बहु महत्त्वपूर्णः प्रश्नः अस्ति। प्रायः प्रतिवर्षम् एतस्मात् सन्दर्भात् प्रश्नाः अपि समागच्छन्ति। व्यावहारिकं व्याकरणम् इत्युक्ते किम्? पूर्वमेव उक्तवान्, व्याकरणं द्विविधं, तात्विकव्याकरणं, व्यावहारिकव्याकरणं। व्यावहारिकव्याकरणस्य अन्य नाम अपि किम् अस्ति इति अत्र प्रश्नः अस्ति। तात्विकव्याकरणम्, अग्रे पुनः अस्ति छद्मव्याकरणं, ब्राह्म्यव्याकरणं, पाणिनिव्याकरणं। सम्यक् उत्तरं ये जानन्ति कामेण्ट् बाक्स् चाट् मध्ये अपि लेखितुम् अर्हन्ति। अस्माकं व्यावहारिकव्याकरणं भवति छद्मव्याकरणम् इति। व्याकरणं द्विविधम् अस्ति, पुनः एकवारं वदामि। अन्यमेकं भवति व्यावहारिकव्याकरणं। व्यावहारिकव्याकरणस्य अन्यनाम भवति छद्मव्याकरणम् इति। अद्य बहुप्रश्नाः शिक्षणपद्धतिसन्दर्भात् एव सन्ति। अग्रिमप्रश्नः अस्ति या विद्या इति। डेस् या विद्या? कण्ठस्थविद्या, मुखस्थविद्या, अग्रे अस्ति विद्यालयस्था विद्या अथवा पुस्तकस्था विद्या। एकं प्रसिद्धं सुभाषितं वर्तते, सुभाषितमेव अत्र उपस्थापयामि। पुस्तकस्थं या विद्या परो हस्ते गतं धनं, कार्यकाले समुत्पन्ने का सा विद्या किं तद् धनम्। अतः अत्र समीचीनं विकल्पः भवति पुस्तकस्थ विद्या। अर्थात् पुस्तके यः विद्या अस्ति, यदि तद् वयं कण्ठस्थं न कुर्मः आवश्यकसमये, तर्हि ज्ञानकाले अर्थात् परीक्षासमये तस्य आवश्यकता भवति, किन्तु तस्मिन् काले अपि तस्य व्यवहारं न भवति। तथैव अस्माकं सविधे धनम् अस्ति, किन्तु तद् धनं वयम् अन्यस्य कृते ददामः। अतः यदि सः अस्माकम् आवश्यकसमये यदि प्रत्यारोपणं न करोति तर्हि तद्धनमपि अस्माकं कस्मिन् कार्ये अपि न भवति। अतः अत्र सम्यक् विकल्पः भवति पुस्तकस्था विद्या परो हस्ते गतं धनम् इति। अग्रिमं प्रश्नं प्रति गच्छामः। अग्रिमप्रश्नः भवति प्रारम्भे उदाहरणप्रदानं कस्य पद्धत्याः अंशः भवति? प्रत्यक्षपद्धति, परोक्षपद्धति, आरोहपद्धति, अवरोहपद्धति। किञ्चित् स्पष्टतां कुर्मः। उदाहरणं कदा दद्मः? नाम व्याकरणशिक्षणे दद्मः। व्याकरणपाठनाय पद्धतिः का अस्ति? आरोहपद्धति, अवरोहपद्धति व्याकरणशिक्षणाय चलति। तथैव प्रत्यक्षपद्धत्याः प्रयोगः कुत्र भवति? प्रत्यक्षपद्धत्याः प्रयोगः भवति गद्यशिक्षणे। परोक्षपद्धत्याः प्रयोगः कुत्र भवति? पद्यशिक्षणे। अतः एतद्द्वयम् उत्तरं भवितुमेव न अर्हति, प्रत्यक्षपद्धति, परोक्षपद्धति, यतोहि गद्यपद्यशिक्षणे चलति। अस्माकं मुख्यमस्ति व्याकरणस्य सन्दर्भात् एव अस्ति, अतः आरोह अथवा अवरोह पद्धतिः भवितुम् अर्हति। अतः आरोहपद्धत्याः सोपानानां विषये सामान्यं वदामि। प्रारम्भिकसमये उदाहरणम्, अनन्तरम् अस्ति द्वितीयनिरीक्षणं, तृतीयनियमनिर्धारणं,
एवं अन्ते अस्ति मूल्याङ्कनम्। एतद् भवति आरोहपद्धत्याः सोपानानि। अग्रे किञ्चित् अवरोहपद्धतिविषये चर्चां पुनः करोमि। अवरोहपद्धत्यां प्रारम्भिकसमये नियमः, अतः अत्र स्पष्टतामेव भवति, यतोहि अवरोहपद्धत्यां प्रारम्भिकसमये नियमनिर्धारणम् आगच्छति, अतः स्पष्ट उत्तरम् अत्र भवति आरोहपद्धतिः इति। आरोहपद्धत्यामेव वयं प्रारम्भिकसमये उदाहरणानि दद्मः। आरोहपद्धत्या अपि इतोपि अन्ये पर्यायनामानि सन्ति अपि, ये जानन्ति ते लिखन्तु, यतोहि बहुवारम् आरोहपद्धत्याः पर्यायवाची नामविषये उक्तवान् एव। अग्रिमप्रश्नः अस्ति, अधोलिखितेषु का आधुनिकवैज्ञानिकपद्धतिः भवति इति प्रश्नः अस्ति। अधोलिखितेषु का आधुनिकवैज्ञानिकपद्धतिः? परंपरागतपद्धति, आरोहपद्धति, हर्वटीयपद्धति, ह्यूरिस्टिक पद्धति। ये सम्यक् उत्तरं जानन्ति कमेण्ट् बाक्स् मध्ये लिखन्तु। अत्यन्त महत्वपूर्ण प्रश्नः एव अस्ति। का पद्धति? आधुनिक पद्धतिः अस्ति, पुनश्च वैज्ञानिका अपि अस्ति। परंपरागतपद्धतिः तु नास्ति, यतोहि परंपरागतपद्धतिः प्राचीनकालेषु प्रचलन् आसीत्। आरोहपद्धतिः व्याकरणशिक्षणे चलति, अतः पूर्णरूपेण वक्तुं न शक्नुमः, यतोहि एषा पद्धतिः एव उत्तमा अस्ति इति। हर्वटीयपद्धतिः अथवा ह्यूरिस्टिक पद्धतिः, एतयोः मध्ये कः एकः भवितुम् अर्हति। सम्यक् उत्तरं ये जानन्ति उत्तरमेव अत्र चार्ट् मध्ये लिखन्तु। अत्र सम्यक् उत्तरं भवति ह्यूरिस्टिक पद्धतिः। ह्यूरिस्टिक पद्धतिः किम् अस्ति? आधुनिकपद्धतिः वर्तते, पुनश्च वैज्ञानिकपद्धतिः अपि वर्तते। अत्यन्त महत्वपूर्ण प्रश्नः, अतः सर्वे तद् स्मरणे अपि स्थापयन्तु। अग्रिमप्रश्नः, उत्कलप्रदेशे व्याकरणशिक्षादानाय का पद्धतिः प्रचलति? वयं जानीमः, वयं सर्वे उत्कलीयाः। उत्कलप्रदेशे व्याकरणशिक्षणाय का पद्धतिः प्रचलति? यथा उत्तरप्रदेशे गुरुकुलेषु व्याकरणशिक्षणाय परम्परागतपद्धतिः चलति, तथैव हिमाचले अपि गुरुकुलेषु परम्परागतपद्धतिः चलति। किन्तु अस्माकम् उत्कले नियमः अस्ति, प्रायः विद्यालयेषु कस्याः पद्धत्याः प्रयोगः अधिकाधिकः भवति? आरोहपद्धतिः, अवरोहपद्धतिः, एबी च किमपि न। सम्यक् उत्तरं ये जानन्ति कमेण्ट् बाक्स् मध्ये लिखितुम् अर्हन्ति। अस्माकम् उत्कलप्रदेशे प्रायतः उभयो आरोहपद्धत्या प्रचलनं भवति, अवरोहपद्धत्या प्रचलनं भवति। अधिकाधिकस्थानेषु केवलम् अवरोहपद्धत्या प्रयोगं कुर्वन्ति, यतोहि अवरोहपद्धत्या प्रचलनम् अत्यधिकं सरलं भवति। आरोहपद्धत्या प्रयोगः किञ्चित् कष्टदायकं भवति। उदाहरणानां सङ्ग्रहः, तेषाम् उपस्थापनम् इत्यादि बहु कष्टं भवति। अतः किन्तु तथापि शिक्षकाः आरोहपद्धत्या अपि प्रयोगं कुर्वन्ति, अतः अत्र समीचीनविकल्पः भवति ए बी च इति। यतोहि उत्कलप्रदेशे उभयोः आरोहपद्धतिः अवरोहपद्धतिः उभयोः प्रयोगः भवति एव। अग्रिमं प्रश्नं प्रति गच्छामः। प्रारम्भिकसमये विदेशे कस्मिन् देशे प्रथमवारं संस्कृतपाठनं प्रारब्धम्? विदेशे कस्मिन् देशे प्रथमवारं संस्कृतपाठनं प्रारब्धम्? वयं तु भारते निवसामः। अस्माकं भारते प्राचीनगुरुकुलपरम्परा आसीत्, तत्र तु संस्कृतपठनं पाठनम् आसीत् एव। तत्र दर्शनं, साहित्यं, मीमांसा, न्याय इत्यादि विषयेषु पठनं पाठनम् आसीत् एव, प्रचलनम् आसीत् एव। किन्तु प्रथमवारं कस्मिन् देशे संस्कृतस्य पाठनं प्रारब्धम्? विकल्पाः सन्ति। अमेरिकादेशे, चीनदेशे, अस्माकं पडोसी देशः भवति एव, पुनश्च अस्ति जापान् देशे, जर्मनी देशे। प्रारम्भिकसमये कस्मिन् प्रदेशे वा कस्मिन् देशे संस्कृतशिक्षायाः प्रारम्भं भवति? विदेशे संस्कृतशिक्षा प्रारम्भम् 18 शताब्द्यामेव भवति। एतदपि किञ्चित् अस्माकं स्मरणे स्थापनीयं, यतोहि 18 शताब्द्याः पूर्वं विदेशे संस्कृतस्य पठनं पाठनं न आसीत्। 18 शताब्द्याम् एव विदेशे संस्कृतस्य पठनं पाठनं चलति। अतः प्रारम्भिकसमये कस्मिन् देशे संस्कृतशिक्षा प्रारब्धम्? अत्र समीचीनविकल्पः भवति जर्मनी देशे। प्रारम्भिकसमये जर्मनी देशे एव संस्कृतस्य शिक्षणं, प्रशिक्षणम् इत्यादिकं प्रारब्धं। रामायणं, महाभारतं, भगवद्गीता इत्यादि सर्वाणि अस्माकं धर्मशास्त्राणि इदानीमपि तत्र पाठयन्ति। तत्र प्रायः जर्मनी प्रदेशे 14 विश्वविद्यालयेषु संस्कृतम् एकं विषयरूपेण तत्र पाठयन्ति। अग्रे पश्यामः। भण्डारकरमतेन व्याकरण अनुवादपद्धतिः भवति कतिविधा? वयं सर्वे जानीमः व्याकरण अनुवादपद्धतिविषये। अतः भण्डारकरमतेन व्याकरण अनुवादपद्धतिः मुख्यतः कतिविधा इति प्रश्नः अस्ति। अत्र विकल्पाः अपि सन्ति। प्रायः सरलः प्रश्नः एव। 2, 3, 4, 5। ये सम्यक् उत्तरं जानन्ति लिखन्तु, यतोहि कष्टः प्रश्नः नास्ति। भण्डारकरमतेन व्याकरण अनुवादपद्धतिः 4 भवति। ते भवन्ति प्रारम्भिकसमये व्याकरण आधारित अनुवादः भवति,
पुनश्च अभ्यासाधारित अनुवादः भवति, पुनः संस्कृतात् मातृभाषां प्रति अनुवादः भवति, पुनः मातृभाषातः संस्कृतं प्रति अनुवादः भवति। एवं प्रकारेण डॉक्टर भण्डारकर मतानुसारं व्याकरण अनुवादपद्धतिः चतुर्विधा भवति। प्रश्न एवं भवितुमर्हति, भारते प्रारम्भिकसमये अनुवादपद्धत्याः आरम्भं कः करोति? तर्हि तत्र लेखितुं शक्नुमः डॉक्टर गोपालकृष्ण भण्डारकरेः। भण्डारकरः एवम् अस्ति, तस्य नाम डॉक्टर गोपालकृष्ण भण्डारकरः। अतः तस्य नाम्ना एव एषा पद्धतिः भारते प्रचलति, अतः भण्डारकरपद्धतिः अपि वदन्ति, गोपालकृष्ण भण्डारकरः इति। अग्रिमं प्रश्नं प्रति गच्छामः। प्रत्यक्षपद्धत्याः प्रयोगः कुत्र भवति? जानीमः प्रत्यक्षपद्धतिः यत् डैरेक्ट् मेथड् इति वदामः, तस्य प्रयोगः कुत्र भवति अथवा कस्मिन् शिक्षणे भवति? व्याकरणशिक्षणे, पद्यशिक्षणे, व्याकरणशिक्षणे वा पद्यशिक्षणे, गद्यशिक्षणे वा नाटकशिक्षणे? प्रत्यक्षपद्धत्याः प्रयोगः कुत्र भवति? उत्तरं ये जानन्ति लिखन्तु। अत्यन्तसरलः प्रश्नः एव अस्ति। प्रत्यक्षपद्धत्याः प्रयोगः गद्यशिक्षणे एव प्रायतः चलति, यतोहि वयं गद्यं डैरेक्ट् पाठयितुं शक्नुमः। व्याकरणं निमित्तं तु आरोह अवरोह पद्धति चलति, व्याकरणनिमित्तम् आरोह पुनश्च अवरोह पद्धति चलति। अन्य पद्धतिः अपि सन्ति, किन्तु उत्कले एतयोः प्रयोगो भवति अधिकाधिकः। तथा पद्यशिक्षणाय यदि पद्यं साक्षात् पाठयितुं न शक्नुमः, तत् पद्यनाटकाय वयं परोक्षपद्धत्याः प्रयोगं कुर्मः। यदि प्रत्येकस्य अर्थं यदि तथैव गद्यानुगुणं कुर्मः चेत् कदाचित् अर्थस्य अनर्थः भवति। अतः नाटकं पुनश्च पद्यं पाठनाय परोक्षपद्धत्याः प्रयोगो भवति। अत्र समीचीनविकल्पः भवति गद्यशिक्षणाय एव प्रत्यक्षपद्धत्याः प्रयोगः भवति। अग्रिमप्रश्नः अस्ति, प्रत्यक्षपद्धत्यां कति सोपानानि सन्ति? कश्चन अत्यन्तं महत्त्वपूर्णः प्रश्नः। कश्चन अपि एतत् प्रश्नं कामेण्ट् बाक्स् मध्ये पृष्टवान्। प्रत्यक्षपद्धत्याः कति सोपानानि सन्ति? 3, 6, 5, 7। सम्यक् उत्तरं ये जानन्ति अत्र लेखितुम् अर्हन्ति। 3 पुनः 6, 5, 7 सम्यक् विकल्पः भवति 5 इति। अत्र प्रत्यक्षपद्धत्याम् अस्माकं 5 सोपानानि सन्ति। सामान्यरूपेण सोपानानां विषये अपि स्पष्टतां करोमि। प्रस्तुतीकरणम्, उपस्थापना, तुलना, आत्मीकरण पुनश्च प्रयोगः। एवं प्रकारेण अत्र 5 सोपानानि सन्ति एव। प्रस्तुतीकरणम्, उपस्थापना, तुलना, आत्मीकरणं, प्रयोगः। एवं प्रकारेण अत्र 5 सोपानानि प्रत्यक्षपद्धत्याम् एव वर्तन्ते। प्रायः एते एव हर्वटीयपञ्चपद्धत्यामपि प्रयोगः भवन्ति। हर्वटीयपञ्चपद्धत्यामपि एतेषां 5 पद्धतीनां प्रयोगः भवति। इदानीं संस्कृतशिक्षणे कति सोपानानां प्रयोगः दृश्यते? प्रत्यक्षपद्धत्याम् अहम् उक्तवान् 5 सोपानानि सन्ति, किन्तु इदानीं संस्कृतशिक्षणे वा संस्कृतशिक्षाक्षेत्रे कति सोपानानां प्रयोगः दृश्यते? 3, 4, 5, 2। पूर्वं तु 5 आसीत् एव, किन्तु इदानीं कति सोपानानि अत्र दृश्यन्ते? अत्र ये समुचितम् उत्तरं जानन्ति कमेण्ट् बाक्स् मध्ये लिखन्तु एव। अत्र समुचितविकल्पः भवति एव तृतीयविकल्पः। तृतीय न उत्तरं भवति तृतीयम् इति। इदानीं संस्कृतशिक्षणे 3 सोपानानाम् एव प्रयोगं भवति। जानीमः तेचके प्रारम्भिकसमये अस्ति उपक्रमः, द्वितीय उपस्थापना पुनश्च प्रयोगः। उपक्रमार्थात् अत्र प्रस्तुतीकरणम् एव आगच्छति। अत्र पूर्वज्ञान, प्रस्तावना इत्यादि सर्वम् आगच्छति। उपस्थापनामध्ये अनुवाचनम्, आदर्शवाचनं, काठिन्यनिवारणम् एतत् सर्वं भवति। पुनश्च प्रयोगे सः विचारविश्लेषणात्मकप्रश्नः, गृहकार्यम् इत्यादि सर्वं प्रयोगे एव भवति। अतः एतत् कश्चन अत्यन्तं महत्त्वपूर्णः प्रश्नः वर्तते एव। अग्रिमः प्रश्नः, परोक्षपद्धत्याः प्रयोगः केन शिक्षणेन सह सम्बन्धितः? परोक्षपद्धत्याः प्रयोगः केन शिक्षणेन सह अत्र सम्बन्धितः अस्ति? 4 विकल्पाः सन्ति एव। गद्यं, पद्यं, व्याकरणं किमपि न। पूर्वमेव अहम् एतस्य उत्तरं स्पष्टतां कृतवान् यत् परोक्षपद्धत्याः प्रयोगः सर्वदा पद्यशिक्षणे एव वयं द्रष्टुं पारयामः। पद्यशिक्षणे एव परोक्षपद्धत्याः प्रयोगः भवति। यतोहि यदि तत्र प्रत्यक्षपद्धत्या यदि चालनं कुर्मः अथवा अनुपालनं कुर्मः, तत्र का समस्या भवति? तत्र अर्थस्य अनर्थः भवति। तत्र यः शब्दः यथा अस्ति तस्य अर्थः तथैव न भवति, तत्र कदाचित् परिवर्तनं भवति। अतः पद्यशिक्षणे सर्वदा परोक्षपद्धत्याः प्रयोगः भवति। अग्रिमः प्रश्नः, पदस्य पृथक्करणं किं भवति? अत्र विकल्पाः सन्ति पदच्छेदः, सूत्रं, व्याख्या,
नियमः। ये सम्यक् उत्तरं जानन्ति कमेण्ट् बाक्स् मध्ये लिखितुम् अर्हन्ति। पदस्य पृथक्करणं भवति पदच्छेदः इति। पृथक्करणं नाम पदच्छेदः इति। इतोपि किञ्चित् पुनः स्पष्टतां करोमि। सूत्रम् इत्युक्ते किं? विक्षिप्तस्य संक्षिप्तः भवति सूत्रम्। विक्षिप्तस्य संक्षिप्तः भवति सूत्रं। पुनश्च व्याख्या किमस्ति? व्याख्या भवति संक्षिप्तस्य विक्षिप्तः इति वक्तुं शक्नुमः। विषयः अस्ति तस्य विस्तृतविवरणमेव भवति व्याख्या। पुनश्च नियमः तु विषये भवन्तः जानन्ति एव, अतः तत्रापि अधिकं चर्चां न कुर्मः। अग्रिमप्रश्नः, अयं प्रश्नः अपि प्रायः परीक्षायाम् आसीत् एव OCSTT 2021 वर्षे। प्रश्नः अस्ति, श्लोके कति पादाः भवन्ति? तत्र प्रश्नः आसीत्, श्लोके कति पादाः भवन्ति? 2, 3, 4, 6। भवन्तः अपि एतस्य सम्यक् उत्तरं दातुम् अर्हन्ति। अत्यन्तः सरलः प्रश्नः अस्ति एव। ये परीक्षायां सम्यक् अपि कृतवन्तः ते तु निश्चयेन दास्यन्ति। श्लोके अस्माकं 4 पादाः एव भवन्ति। अग्रिमप्रश्नः, अन्वयपद्धत्याः कः समीचीनक्रमः? अन्वयपद्धतिं तु जानीमः वयं, किन्तु अन्वयपद्धत्याः समीचीनक्रमः कः इति अत्र प्रश्नः अस्ति। अत्यन्त उपयोगी प्रश्नः अस्ति, परीक्षा उपयोगी प्रश्नः। अतः किञ्चित् ध्यानेन सह भवन्तः एतत् पश्यन्तु। ये सम्यक् उत्तरं जानन्ति अपि कामेण्ट् बाक्स् मध्ये अपि उत्तराणि दातुम् अर्हन्ति। प्रश्नः अस्ति, अन्वयपद्धत्याः कः समीचीनक्रमः? कर्ता विशेषण क्रिया कर्म, कर्ता कर्म विशेषण क्रिया, कर्ता कर्म क्रिया विशेषणम्, अग्रे अस्ति कर्ता क्रिया कर्म विशेषणम्। ये सम्यक् उत्तरं जानन्ति ते अत्र वक्तुम् अर्हन्ति। अन्वयपद्धत्या अर्थात् पद्यशिक्षणे अन्वयपद्धत्याः प्रयोगः भवति। यदा वयम् अन्वयपद्धत्याः प्रयोगं कुर्मः तदा प्रारम्भिकसमये वयं कर्तृपदस्य एव चयनं कुर्मः। अतः सर्वत्र कर्ता अस्ति एव प्रारम्भे। अनन्तरं किं भवति? कर्ता अनुगुणं क्रियापदस्य अपि चयनं भवति। तत्र किं भवति? कर्ता यदि यस्मिन् पुरुषे यस्मिन् वचने अस्ति तदनुगुणं क्रियापदस्य चयनं भवति। अतः क्रियापद कुत्र अस्ति? द्वितीये पश्यन्तु, अन्ते एव अस्ति। अतः समीचीनविकल्पः एतदेव भवति। कर्ता कर्तृपदस्य चयनम्, अनन्तरं क्रियापदस्य चयनम्, अनन्तरं कर्मपदस्य चयनं भवति, तदनु विशेषणस्य चयनं भवति। एषः अन्वयपद्धत्याः एव क्रमः वर्तते। अग्रिमं प्रश्नं प्रति गच्छामः। अत्यन्तपरीक्षा उपयोगी प्रश्नः अस्ति, अतः एतत् सर्वे स्मरणे स्थापयन्तु। अन्वयपद्धत्याः समीचीनक्रमः। अग्रिमप्रश्नः तथैव पद्यशिक्षण अन्वयपद्धतितः एव वर्तते। दण्डान्वयपद्धत्याः कः समीचीनक्रमः? दण्डान्वयपद्धतिं वयं तु जानीमः एव। दण्डान्वयपद्धत्याः समीचीनक्रमः कः? दण्डान्वयपद्धत्या अत्र विकल्पाः सन्ति। विशेष्य कर्म क्रिया असमापिका क्रिया विशेषणम्। अग्रे अस्ति विशेषणं विशेष्य क्रिया असमापिका क्रिया। अनन्तरम् अस्ति विशेष्य विशेषण क्रिया असमापिका क्रिया। अनन्तरम् अस्ति क्रिया असमापिका क्रिया विशेष्य विशेषणं। जानीमः वयमेव अन्वयपद्धति द्विविधम् अस्ति। एकमस्ति दण्डान्वयपद्धति, खण्डान्वयपद्धति। खण्डान्वयपद्धति प्रश्नोत्तरपद्धति भवति, किन्तु दण्डान्वयपद्धति या अस्ति सा किं भवति? गद्ययुक्तमेव भवति। सम्पूर्णपादस्य एव अन्वयम् एषः करोति, गद्यरूपेण परिप्रकाशयति। अतः प्रारम्भिकसमये किं भवति? विशेषणपदस्य अन्वेषणं भवति। दण्डान्वयपद्धत्यां प्रारम्भिकसमये विशेषणपदस्य अन्वेषणं भवति। अतः पश्यन्तु अत्र विशेषणपदः कुत्र अस्ति? न, द्वितीयविकल्पे अस्ति। विशेषणपदस्य अन्वेषणात् परं विशेष्यस्य अन्वेषणं भवति। विशेषणात् परं विशेष्यपदः यः अस्ति तस्य अन्वेषणं भवति। तदनन्तरं क्रियायाः अनन्तरम् असमापिका क्रिया अर्थात् प्रत्ययुक्त ये पदाः सन्ति तेषाम् अन्वेषणं भवति। अतः अत्र समीचीनविकल्पः भवति द्वितीयविकल्पः, विशेषणं विशेष्य क्रिया असमापिका क्रिया इति। अग्रिमं प्रश्नं प्रति गच्छामः। उत्कलप्रदेशे षष्ठश्रेणीछात्राणां कृते प्रकाशितसंस्कृतपुस्तकस्य नाम किम्? वयं सर्वे उत्कलीयाः, वयं जानीमः अपि। अस्माकम् उत्कलप्रदेशे षष्ठीकक्षातः एव संस्कृतम् अनिवार्यरूपेण अस्ति। षष्ठी-सप्तमी वर्षद्वयं 2010 तमवर्षतः एव। अनन्तरं किन्तु तत्र षष्ठीकक्षायाः छात्राणां कृते यः संस्कृतपुस्तकम् अस्ति, यत् संस्कृतपुस्तकम् अस्ति तस्य नाम किम् अस्ति? वक्तुं शक्नुवन्ति, ये जानन्ति ते वदिष्यन्ति अवश्यमेव। संस्कृतसौरभं, संस्कृतमञ्जरी, भाषाकलिका, भाषासोपान प्रथमम्। अत्र सम्यक् विकल्पः भवति भाषाकलिका इति। षष्ठश्रेणी छात्राणां कृते अत्यन्त सरलभाषया
सुन्दरभाषया लेखनम् अस्ति एव। पुस्तकस्य नाम अस्ति भाषाकलिका इति। अत्यन्तं महत्त्वपूर्णः प्रश्नः अस्ति एव। अग्रिमप्रश्नः अस्ति बालकः मिथ्या क्रन्दति वाक्येऽस्मिन् अव्ययपदं चिन्वतु। यदि वाक्ये यदि कश्चन अव्ययपदम् अस्ति चेत् अव्ययपदं चिन्वतु इत्यत्र वदति। बालकः मिथ्या क्रन्दति किमपि न। सम्यक् उत्तरं ये जानन्ति ते तु अत्र वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं भवति मिथ्या इति। मिथ्या इति वदामः चेत् केचन चिन्तयन्ति मिथ्या कथम् अव्ययपदं भवति। वयं तु वदामः सः मिथ्यां वदति, सः मिथ्यया सर्वदा आचरति, किन्तु मिथ्या एतत् पदम् अस्ति यत् एतत् एकम् अव्ययपदम् एव अस्ति। मिथ्या अव्ययपदं भवति। अतः यदापि वाक्यं वदामः स मिथ्या वदति, मिथ्यां वदति अशुद्धं भवति। स मिथ्या वदति, यथा वृथा परिश्रमं करोति, वृथया परिश्रमं करोति इति अशुद्धं। वृथा परिश्रमं करोति, स मिथ्या वदति, मिथ्या आचरति, मिथ्यामिति न भवति। मिथ्या अव्ययपदमस्ति। अग्रे पश्यामः। मलयालम भाषा डेस् परिवारस्य अंशः। वयं सर्वे जानीमः एव मलयालम भाषा डेस् परिवारस्य अंशः। द्राविड, आर्य, अनन्तरमस्ति वैदिक, पुनः भारतीयः। ये सम्यक् उत्तरं जानन्ति ते अत्र उत्तरमपि लिखितुम् अर्हन्ति। मलयालम भाषा भवति। उत्तरं ये जानन्ति अवश्यम् अत्र संस्थापयन्तु एव। अहम् अस्य उत्तरं न वदामि, यतो हि अत्यन्तः सरलः प्रश्नः वर्तते एव एतत्। समीचीनविकल्पो द्राविड भवति। अग्रे गच्छामः। कदा प्राथमिकशिक्षकाणां प्रशिक्षणकेन्द्रेषु सर्वकारः संस्कृतविषयं योजयति। प्राथमिकशिक्षक अर्थात् यत् अस्माकं वदामः सामान्यभाषा सिटि इति वदामः, सर्वकारीयभाषा भवति तद् डीलिट् इति। डीलिट् इति भवति। किञ्चित् तद् नाम अत्र लेखने समस्या भवति। तत्र डीलिट् मध्ये अथवा सिटि मध्ये सर्वकारः कदा संस्कृतविषयं स्थापयति, अर्थात् प्राथमिक ये शिक्षकाः भविष्यन्ति ते संस्कृतभाषामपि पठिष्यन्ति, तेषां प्रशिक्षणं संस्कृतभाषाक्षेत्रे भविष्यति। तदर्थं कदा सर्वकारः सूचनां निष्कासयति, 2000 आरम्भं करोति। सूचना तु न, विषयम् आरम्भं करोति। 2010, 2012, 2019, 80 अथवा पुनश्च अत्र अस्ति 2013 एतत् भवति। 2013 ये सम्यक् उत्तरं जानन्ति ते अत्र लिखितुम् अर्हन्ति। अत्र सम्यक् विकल्पः भवति 2013 तमवर्षे। 2013 तम वर्षे एव सर्वकारः प्राथमिकशिक्षकाणां कृते प्रशिक्षणस्य व्यवस्थां प्रारम्भं करोति। अत्र 1980 मध्ये किम् अस्ति, सदाशिवपरिसरे BEd आरम्भः भवति। 2010 तमवर्षे तृतीयभाषारूपेण संस्कृतस्य पठनपाठनम् आरम्भः भवति। अनन्तरं 2012 मध्ये जगन्नाथविश्वविद्यालये संस्कृतस्य आरम्भः भवति, शिक्षाशास्त्रीविभागस्य आरम्भः भवति, क्षम्यतां। किन्तु 2013 तमवर्षे प्राथमिकशिक्षकाः ये सन्ति, अर्थात् षष्ठीतः दशमीपर्यन्तं ये शिक्षकाः, क्षम्यतां षष्ठीतः सप्तमी एतयोः मध्ये ये विषयाः शिक्षकाः सन्ति, तेषां कृते एकं संस्कृतविषयं सर्वकारः स्थापयति। अग्रिमप्रश्नः। अभिहितं, अयं प्रश्नं कश्चन एव वाट्सप् द्वारा एव पृष्टवान्, अतः एतत् प्रश्नम् अहम् अत्र संस्थापितवान्। अभिहितम् अत्र प्रत्ययं किम् अस्ति इति प्रश्नः अस्ति। ये सम्यक् उत्तरं जानन्ति अत्र लिखितुम् अर्हन्ति। अतः सम्यक् विकल्पः भवति धा इति। अभिधा जुक्ततः अभिहितम् इति भवति। अग्रिमप्रश्नः। का कालिदासस्य संदिग्धा कृतिः भवति वा अस्ति। रघुवंशम्, अभिज्ञानशाकुन्तलं, कुमारसम्भवं, मालविकमित्रं। सम्यक् उत्तरं ये जानन्ति ते अत्र उत्तराणि लिखितुम् अर्हन्ति। सम्यक् विकल्पः भवति अभिज्ञानशाकुन्तलम् इति। अग्रिमप्रश्नः। बाणभट्टप्रणीतं महाकाव्यं किम्। अत्र पुनः एव आगच्छति, संस्कृतसाहित्यसन्दर्भात् प्रश्नाः सन्ति। बाणभट्टप्रणीतं गद्यकाव्यं किम्। अत्र सम्यक् उत्तरं भवति कादम्बरी। बाणभट्टस्य कृतिः भवति कादम्बरी। कादम्बर्याः रचना बाणभट्टः करोति, अतः सम्यक् विकल्पः भवति बाणभट्टस्य कादम्बरी। गीतागोविन्दकाव्ये कति सर्गाः सन्ति। वयं सर्वे जानीमः गीतागोविन्दविषये। गीतागोविन्दस्य रचयिता भवन्ति जयदेवः, जानीमः एव, अत्र संशयः नास्ति। पुनश्च सः भोजदेवस्य लक्ष्मणसेनस्य, क्षम्यतां, स लक्ष्मणसेनस्य एव सभारत्नः आसीत्। भोजदेवः तु न, लक्ष्मणसेनस्य एव, राजा लक्ष्मणसेनस्य सभारत्नः आसीत्। तस्य कृतिः यदासीत् गीतागोविन्दे, गीतागोविन्दे 12 सर्गाः सन्ति। अग्रिमं प्रश्नं प्रति गच्छामः। श्रीहर्षस्य रचना का। वयं सर्वे जानीमः श्रीहर्षं, तस्य रचना का अस्ति श्रीहर्षस्य। शिशुपालवधं, रघुवंशं,
नैषधीयचरितं जानकीहरणं। सम्यक् उत्तरं ये जानन्ति ते तु अधोभागे कमेण्ट् बाक्स् मध्ये उत्तराणि लेखितुम् अर्हन्ति। श्रीहर्षस्य का रचना प्रसिद्धा अस्ति वा समाजे उपलब्धा अस्ति। अत्र सम्यक् उत्तरं भवति नैषधीयचरितम् इति। अग्रिमप्रश्नः, कस्य कवेः पदलालित्यं प्रसिद्धं? कस्य कवेः पदलालित्यं प्रसिद्धम्? एतत् पदलालित्यसन्दर्भात् अस्ति। एकं श्लोकम् अस्ति, श्लोकं तु न वदामः, सुभाषितम् इति वक्तुं पारयामः। किमत्र भवति? उपमा कालिदासस्य भारवे अर्थगौरवम् दण्डीना पदलालित्यं माघे सन्ति त्रयो गुणाः इति। अतः अत्र भवन्तः एतद् वाक्यं श्रुत्वा एव भवन्तः उत्तरं ज्ञातवन्तः इति चिन्तयामि। भासस्य तु न भवति एव, बाणभट्टस्यपि न भवति, कालिदासस्यपि न भवति। अतः अत्र सम्यक् उत्तरं भवति दण्डिनः एव, यतोहि दण्डिनः पदलालित्यं प्रसिद्धं भवति। पुनरेकवारं तत् श्रावयामि। उपमा कालिदासस्य भारवे अर्थगौरवं दण्डीनः पदलालित्यं माघे सन्ति त्रयो गुणाः। अतः एतद् वाक्यं वाक्यद्वयं भवन्तः अवश्यं स्मरणे स्थापयन्तु। अत्यन्तं महत्त्वपूर्णवाक्यमस्ति। कालिदासस्य रचनाशैली कीदृशी अस्ति? बहुवारं प्रश्नः आगच्छति। अतः कालिदासस्य एतस्मात् सन्दर्भात् लाटी, वैदर्भी, गौडी, पाञ्चाली उत्तरमपि बहु सरलं भवति। कालिदासस्य रचना कीदृशी अस्ति, यथा भासस्य सरला अस्ति तथैव कालिदासस्य रचना कीदृशी सन्ति, उत्तराणि ये जानन्ति ते वक्तुम् अर्हन्ति। पूर्वमपि अहं कालिदासस्य सन्दर्भे एकं स्वतन्त्र वीडियो निर्मितवान्, तदपि भवन्तः द्रष्टुम् अर्हन्ति। तस्य लिङ्क् भवन्तः ऐ बटन् तः प्राप्तुमपि अर्हन्ति। तत्र कालिदासस्य कृति, तस्य जीवनचरित्रं, पुनश्च प्रत्येकस्य कृतिविषये अपि सामान्यरूपेण तत्र चर्चा अस्ति एव। अतः तदपि भवन्तः द्रष्टुम् अर्हन्ति। अस्तु, इदानीं पश्यामः कालिदासस्य रचनाशैलीविषये। एतस्य उत्तरं ये जानन्ति कमेण्ट् बाक्स् मध्ये लिखन्तु एव, यतोहि अत्यन्तं सरलः प्रश्नः। एतस्य उत्तरस्य वक्तव्यस्य अपि आवश्यकता अपि न भवति। अग्रिमं प्रश्नं प्रति गच्छामः। दण्डीनः प्रबन्धाः कति सन्ति एव? दण्डीनः कति प्रबन्धाः अत्र सन्ति? 3, 4, 5, 6। दण्डीं जानीमः एव। दण्डिनः पदलालित्यम् इति अपि वाक्यं प्रसिद्धम् अस्ति। अतः दण्डीनः कति प्रबन्धाः प्रसिद्धाः सन्ति? ये उत्तरं जानन्ति लिखन्तु। अत्यन्तं सरलाः प्रश्नाः सन्ति एव, यतोहि संस्कृतसाहित्यसन्दर्भात् तथा प्रश्नाः न समागच्छन्ति। यथा वयं स्थापयामः, चिन्तयामः, सम्पूर्ण संस्कृतसाहित्यं पठामः, तादृशाः प्रश्नाः न समागच्छन्ति। सामान्याः सरलाः प्रश्नाः एव समागच्छन्ति। दण्डीनः 3 प्रबन्धाः एव अत्र प्रसिद्धाः सन्ति। यदि तस्य पूर्वप्रश्नस्य यदि उत्तरं न जानन्ति तर्हि तत्र कमेण्ट् बाक्स् मध्ये लिखन्तु, तस्य उत्तरं तत्रैव अहं समाधानं करोमि। अग्रिमः प्रश्नः अस्ति। अयं प्रश्नः तु एतद् 28 प्रश्नः तु संस्कृतसाहित्यसन्दर्भात् आसीत्। इदानीं 29 प्रश्नः संस्कृतव्याकरणसन्दर्भात् अस्ति, सन्धिविच्छेदसन्दर्भात् एव वर्तते। गङ्गैव अत्र सन्धिविच्छेदं करोतु। गङ्गेनयुक्त इव, गङ्गायुक्त इव, गङ्गा इव, अग्रे अस्ति गङ्गी इव। ये सम्यक् उत्तरं जानन्ति लिखितुम् अर्हन्ति। अत्यन्तं सरलः प्रश्नः। नवमश्रेणी ये छात्राः सन्ति तेपि एतस्य प्रश्नस्य उत्तरं दातुम् अर्हन्ति। अतः ये जानन्ति उत्तरं लिखन्तु। सरलः प्रश्नः एव अस्ति। गङ्गेव, गङ्गायुक्त इव, गङ्गेव इति शुद्धमेव भवति, अन्यं नास्ति। अतः गङ्गा इव, गङ्गायुक्त इव, गङ्गेव इति शुद्धं भवति। अग्रिमप्रश्नः पुनश्च सन्धिविच्छेदसन्दर्भात् एव अस्ति। कस्मिंश्चित् सन्धिविच्छेदं करोतु। अतः सम्यक् उत्तरं भवति। चिन्तयन्तु भवन्तः अपि। कस्मिन् युक्तचित्, कस्मात् युक्तचित्, कः युक्तचित्, कयोः युक्तचित्। एकस्य एकं समाधानमपि कुर्मः। कस्मिन् युक्तचित् कस्मिंश्चित्, कस्मात् युक्तचित् कस्माच्चित् भवति, कः युक्तचित् कश्चित् भवति, कयोः युक्तचित् कयोश्चित् इति भवति। अतः अत्र सरलम् उत्तरं भवति। वयमपि ज्ञातवन्तः एतस्य उत्तरं सम्यक् उत्तरं किं भवति? कस्मिन् युक्तचित् कस्मिंश्चित् इति भवति। बहुवारमपि प्रयोगः भवति कस्मिंश्चित् वनप्रदेशे, अथवा एवं किमपि वाक्यमपि प्रसिद्धमपि अस्ति। अतः एते एव अद्यतन आसन् एव 30 प्रश्नाः। भवन्तः कियत् अङ्कान् आनीतवन्तः अत्र चाट् बाक्स् मध्ये अपि उत्तरं दातुम् अर्हन्ति, कमेण्ट् बाक्स् मध्ये अपि वक्तुम् अर्हन्ति। वयं पुनः मिलामः आगामी दिवसे। तत्र वयम् इतोपि संस्कृतशिक्षणसन्दर्भात्, संस्कृतसाहित्यसन्दर्भात्, पुनश्च संस्कृतव्याकरणसन्दर्भात् ये महत्त्वपूर्णप्रश्नाः भवन्ति तेषाम् उपरि अपि चर्चां कुर्मः, जानीमः तेषां सम्यक् उत्तरं। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्। धन्यवादः मित्राणि।